दशकं 10 सृष्टिभेदम् वैकुण्ठवर्धितबलोदभवत्प्रसादादम्भोजयोनिरसृजत् किल नीवदेगान्तास्नूनि भूरुगभयानि ददाति रष्टां जातिं मनुष्यनिवान् न विदेव वेदां विद्याग्रहास्मि मदिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्धावताम् असपदार्थविधान तूनः तेने त्वदीयचरणस्मरणं विरुद्धे तावल्तसच्च मनसा सनकं सनन्तं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमाना त्वत्पादभक्तिरधिका जगृह्णवाणीं तावत् प्रकोपमुदितं प्रतिरुद्धतोऽस्य भ्रूमध्यतो जनिमृडो भवरे गजेशः नामानि मे कुरु पदानि च विचिञ्चेत् आदौ किल तेन स रुद्रनामा एकादशाक्वयतया च विभिन्नरूपम् रुद्रं विदाय दैरावनिदा च दत्त्वा सावञ्जदत्तजपसानि भवत्प्रणुन्नः प्रागप्रजा विरचनाय च सादरं तं रुद्राविदिष्टभयदा विधिरुद्रसङ्ग सम्भूर्यमाण भुवन त्रयविदचेता मामा प्रजा सृजदभश्चरमङ्गलायेते याचष्टतं कमलभूर्भवरीरिदात्मा तस्यादसर्गरसिकस्य मरीचिरस्त्रिः तत्राङ्गिरा क्रतुमुनि पुलगः पुलस्य अङ्गादजायद भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदातः जन्मादिकानभिसृजन्नद कर्धमं च वाणिं विदाय विधिरङ्गजदङ्गुलोभूत् तद्बोधितैः सनगदक्षमुखे स्तनूजैः उद्बोधितश्च विररामतमो विमुञ्जन् वेदान् पुराणनिवहान् अपि सर्वविद्या कुर्वन्निजाननगणा चरुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवं तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमददेहमजोऽभिवज्य स्त्रीपुंसभावम् अभजन् मनुतद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धय त्वं गोविन्दमारुतपुरेश निरुन्धि लोकान् ॐ श्रीधराय नमः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।